संस्कृतं विश्वभाषा, देवभाषा। अतः देवकार्यक्रमे देवभाषायां वक्तव्यम् इति अपेक्षा। सर्वभाषाणां मूलं संस्कृतं, सर्वभाषाणां जननी संस्कृतं। तुळुभाषायाः, कन्नडभाषायाः, मलयाळभाषायाः, हिन्दीभाषायाः, तमिळ्भाषायाः, तेलुगुभाषायाः सर्वभाषाणां माता संस्कृतं। न केवलं भारतीयभाषाणां परन्तु आङ्ग्लभाषायाः अपि मूलं संस्कृतं। संस्कृतभाषायाः माता आङ्ग्लभाषायां मदर्, संस्कृतभाषायाः पिता आङ्ग्लभाषायां फादर्, संस्कृतभाषायाः भ्राता आङ्ग्लभाषायां ब्रदर्, संस्कृतभाषायाः स्वसा आङ्ग्लभाषायां सिस्टर्, संस्कृतभाषायाः सूनुः आङ्ग्लभाषायां सन्। पिता फादर्, माता मदर्, भ्राता ब्रदर्, स्वसा सिस्टर्, सूनु सन्। एवं समग्रम् आङ्ग्लकुटुम्बं संस्कृतभाषया उत्पन्नम्। अतः संस्कृतभाषा सर्वभाषाणां जननी विश्वभाषा। अन्याः भाषाः प्रादेशिकभाषाः। अस्माकं तुळुभाषा केवलं डिस्ट्रिक्ट् भाषा, अत्र मङ्गळूरु उडुपि मध्ये एव वर्तते। कन्नडभाषा राज्यभाषा कर्नाटकराज्ये, हिन्दीभाषा राष्ट्रभाषा, आङ्ग्लभाषा अन्ताराष्ट्रीयभाषा, संस्कृतभाषा अन्तर्लोकीयभाषा, परलोके अपि संस्कृतभाषा वर्तते। यदि देवलोकगमनं भवति संस्कृतभाषायां व्यवहारः कर्तव्यः। देवभाषा, यदि संस्कृतभाषा नास्ति स्वर्गलोकस्य वीसा नास्ति। अतः स्वर्गगमन अपेक्षा यदि वर्तते अवश्यं संस्कृतभाषा प्राप्तव्या। अतः संस्कृतभाषा पवित्रभाषा, पावनभाषा, श्रेष्ठभाषा, विश्वभाषा, पावनभाषा। अतः श्रीकृष्णस्य मासोत्सवसमर्पणं संस्कृतभाषायां कर्तव्यम् इति मम अपेक्षा जाता। अस्माभिः देवपूजा संस्कृतभाषायां क्रियते, देवभाषायाम्। अतः समर्पणमपि देवभाषायां कुर्मः। एकमासस्य उत्सवः समर्पणम् अद्य भवति। श्रीकृष्णमासोत्सवः न केवलं मासोत्सवः, मासद उत्सवः। सर्वदा स्मरणम् आवश्यकं। मनसि मासद उत्सवः श्रीकृष्णमासोत्सवः भवति। ಇದು ಏಷ್ಯಾನೆಟ್ ನ್ಯೂಸ್ ನೆಟ್ವರ್ಕ್ ಪ್ರಸ್ತುತಿ. ನೀವು ನೋಡ್ತಿದ್ದೀರಾ ಏಷ್ಯಾನೆಟ್ ಸುವರ್ಣ ನ್ಯೂಸ್.